सोमा कृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन्। ॐ उदित्यं जातवेदशं देवं वहन्ति केतवः दृशे विश्वाय सूर्यम्। ॐ चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तङ्गकाय कश्यपस्य गोत्राय। ॐ नमो भगवते सूर्यनारायणाय नमः। सूर्यार्घदानं समर्पयामि। श्री सूर्यनारायणाय नमः। ॐ जवाकुष्मसङ्काशं काश्यपेयं महाद्युतिं सूर्यदेव प्रसीद प्रसीद प्रसीद। ॐ एते गन्धपुष्पे ॐ दीपस्थितदेवताभ्यो नमः। एतानि गन्धाक्षतपुष्पाणि दीपस्थितदेवताभ्यो नमः। ॐ भो दीप देवरूपस्त्वं कर्मसाक्षी च कर्मकृत् यावत् कर्म समाप्ति स्यात् तावत् त्वं सुस्थिरो भव। गणेशादि नाना देवता पूजा पूर्वक सांब सदाशिव पूजा पूजन सहित रुद्राभिषेक कर्मणि ॐ पुण्याहं भवन्तो ब्रुवन्तु। ॐ पुण्याहं भवन्तो ब्रुवन्तु। ॐ पुण्याहं भवन्तो ब्रुवन्तु। ॐ पुण्याहं ॐ पुण्याहं ॐ